द्वात्रिंशः सर्गः सीतावितर्कः। ततः शाखान्तरे लीनम् दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रम् तम् विद्युत्सङ्घातपिङ्गलम्। सा ददर्श कपिम् तत्र प्रश्रितम् प्रियवादिनम् पुल्लाशोकोत्कराभासम् तप्तचामीकरेक्षणम्। मैथिली चिन्तयामास विस्मयम् परमम् गता। अहो भीममिदम् रूपम् वानरस्य दुरासदम् दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा। विललापभृशम् सीता करुणम् भयमोहिता। राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी। रुरोद बहुधा सीता मन्दम् मन्दस्वरा सती। सा तम् दृष्ट्वा हरिश्रेष्ठम् विनीतवदुपस्थितम् मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। सा वीक्षमाणा पृथुभुग्नवक्त्रम् शाखामृगेन्द्रस्य यथोक्तकारम् ददर्श पिङ्गाधिपतेरमात्यम् वातात्मजम् बुद्धिमताम् वरिष्ठम्। सा तम् समीक्षैव वृषम् विसंज्ञा गता सुकल्पेव बभूव सीता। चिरेण संज्ञाम् प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा। स्वप्ने भयायम् विकृतोऽद्य दृष्टः शाखामृगः शास्त्रगणैर्निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः। स्वप्नोऽपि नायम् न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः। सुखम् हि मे नास्ति यतोऽस्मि हीना तेनोन्दुपूर्णप्रतिमाननेन। रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवतीतमेव तस्यानुरूपाम् च कथाम् तमर्थम् एवम् प्रपश्यामि तथा शृणोमि। अहम् हि तस्याद्य मनोभवेन सम्पीडिता तद्गत सर्वभावा विचिन्तयन्ती सततम् तमेव तथैव पश्यामि यथा शृणोमि। मनोरथस्यादिति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि। किम् कारणम् तस्य हि नास्ति रूपम् सुव्यक्तरूपश्च वदत्ययम् माम्। नमोऽस्तु वाचस्पतये सवज्रिने स्वयम्भुवे चैव हुताशनाय च। अनेन चोक्तम् यदिदम् ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24 संहितायाम् सुन्दरकाण्डे सीतावितर्को नाम 32 सर्गः।